श्रुतीनां भूषणानां ते शङ्के रङ्गेन्द्रपादुके मिथः सङ्घर्षसञ्जातं रजः किमपि सिञ्चितम् मुरभिन्मणिपादुके भवत्याः स्तुतिमः कर्णजतां मया निबद्धाम् अपधीरयसीव मञ्जुनादैः अचमत्कारवचांसि दुर्जनानाम् विहितेष्वभिवादनेषु वेदैः गमनोदीरितगर्भरत्ननादा मधुरं मधुवैरिपादरक्षे भवती प्रत्यभिवादनं विधत्ते स्वदते किमिहैव रङ्गनाथः मयि तिष्ठन् यदि वा पदे परस्मिन् इति पृच्छसि देवि नूनमस्मान् मधुरैस्त्वं मणिपादुके निनादैः अपरोधगतस्य रङ्गभर्तुः गतिषु व्यञ्जितगर्भरत्ननादा प्रतिसल्लपसीव पादुके त्वं कमलानूपुरमञ्जुषिञ्जितानाम् मुरभिच्चरणारविन्दरूपं महितानन्दमवाप्य पूरुषार्थम् अनघैर्मणिपादुके निनादैः अहमन्नादयितीव गायसि त्वम् मधुवैरिपदाम्बुजं भजन्ती मणिपादावनि मञ्जुषिञ्जितेन पठसीव मुहुस्वयं प्रजानाम् अपरो यज्ञमरिष्टशान्तिमन्त्रम् श्रुतिभिः परमं पदं मुरारेः अनिदङ्कारमनेवमित्युपात्तम् इदमित्थमिति ब्रवीषि नूनम् मणिपादावनि मञ्जुभिः प्रणादैः मुनयः प्रणिधान सन्निरुद्धे हृदि रङ्गेश्वररत्नपादुके त्वाम् विनिवेश्य विभावयन्त्यनन्याः प्रणवस्य प्रणिधिं तव प्रणादम् मधुरं मणिपादुके प्रवृत्ते भवति रङ्गपतेर्विहारकाले अभयार्तनया समभ्युपेतान् अविसंवादयतीव मञ्जुनादैः श्रवसोर्मम पारणां दिशन्ति मणिपादावनि मञ्जुळैः प्रणादैः रमया क्षमया च दत्तहस्तं समये रङ्गधुरीनमानयेथाः अनुयाति नित्यममृतात्मिकां कलां तव रङ्गचन्द्रमणिपादुझङ्कृतम् श्रवसा मुखेन परिभुज्य जक्षणात् अजरामरत्वमुपयान्ति साधवः परुषैरजस्रमसतामनर्थकैः परिवादपैषु न विकथनादिभिः मधुकैटभारिमणिपादुके मम श्रुतिदुष्कृतानि विनिवारयस्मनैः पादुके परिजनस्य दूरतः सूचयन्ति खलु तावकास्वनाः लीलया भुजगतल्पमुज्झतः श्रीमतस्त्रिचतुरान् पदक्रमान् देवि दैत्यदमनाय सत्वरं प्रस्थितस्य मणिपादुके प्रभोः विश्वमङ्गलविशेषसूचकं शाकुनं भवति तावकमृतम् दातुमर्हसि तदा मम श्रुतौ देवि रङ्गपतिरत्नपादुके विह्वलस्य भवतीयसिञ्चितं स्वादुकर्णरसनारसायनम् अहमुपरि समस्तदेवतानाम् उपरि ममैष विभाति वासुदेवः तदिह परतरं न किञ्चिदस्मात् इति वदसीव पदावनि प्रणादैः अवनत विबुधेन्द्रमौळिमाला मधुमदशिक्षितमन्थरप्रयाता प्रथयसि परिरब्धशौरिपादा मणिकलहेन विजातजल्पितानि आस्थानेषु त्रिदशमहितान् वर्तयित्वा विहारान् स्थाने स्थाने निजपरिजनं पारयित्वा यथार्हम्
पासागारं स्वयमुपसरन् पादुके मञ्जुनादाम् आपर्यङ्गान्न खलु भवति रङ्गनाथो जगाति अन्तर्यस्तैर्मणिभिरुदितं पादुके रङ्गबन्धौ मन्दं मन्दं निहितचरणे मञ्जुलं ते निनादम् पश्यन्त्यादिक्रमपरिणतेः प्राप्तनीं तां परायाः मन्ये मित्रावरुणविषयादुच्छरन्तीमवस्थाम् प्रख्यातानां परिषदि सदां कारयित्वा प्रतिज्ञां प्रायेण त्वां प्रथितविभवां वर्णयन्ती मया त्वम् पादन्यासक्रममनुगुणं प्राप्य रङ्गाधिराजात् पद्यारम्भान् गणयसि परं पादुके स्वैर्निनादैः विष्णोरस्मिन् पदसरसिजे वृत्तिभेदैर्विचित्रैः ऐदम्पर्यं निगमवचसाम् ऐककण्ठेन सिद्धम् इत्थं पुंसाम् अनिपुणधियां पादुके त्वं तदेव स्पृष्ट्वा सत्यं वदसि नियतं मञ्जुना शिञ्जितेन आम्नाजैस्त्वामनितरपरैस्तोतुमभ्युद्यतानां मध्ये भक्त्या मधुविजयिनः पादुके मोघभाजाम् शिक्षा तत्त्वस्खलितवचसां शिक्षयस्येव पुंसाम् मात्रादीनि स्वयमनुपदं मञ्जुभिः स्वैर्निनादैः लक्ष्मीकान्तं कमपि तरुणं रथ्यया निष्पतन्तं रागाद्द्रष्टुं त्वरितमनसां राजधानी वधूनाम् प्रत्यादेशं भजति मधुरैः पादुके शिञ्चितैस्ते चेतोहारी कुसुमधनुषः शिञ्चिनी मञ्जुनादः रङ्गाधीशे सह कमलया सादरं यायजूकैः सारं दिव्यं सवनहविषां भोक्तुमाहूयमाने नेदीयोभिर्निगमवचसां नित्यमंहः प्रतीपैः प्रत्याह्लापं दिशति भवति पादुके शिञ्चिदैः स्वैः उपास्य नूनं मणिपादुके त्वां रङ्गेशपादाम्बुजराजहंसीं पत्युः प्रजानामलभन्तपूर्वं मञ्जुस्वनं वाहनराजहंसाः अनादिमाया रजनीवशेन प्रस्मापभाजां प्रतिबोधनार्हाम् पश्यामि नित्योदितमासरस्य प्रभातनान्दीमिव पादुके त्वाम् शृणोतु रङ्गाधिपतिः प्रजानाम् आर्तध्वनिं क्वापि समुज्जिहानाम् इतीव मत्वा मणिपादुके त्वं मन्दः प्रचारैर्मृदु सिञ्जितासि अन्ते ममार्तिं शमयिष्यतस्ताम् अग्रेसराण्यापततो मुरारेः श्रमोपपन्नः शृणुयां भवत्याः शीतानि पादावनि सिञ्जितानि स्वादूनि रङ्गेश्वरपादरक्षे श्रोत्रेः पिबन्तस्तव सिञ्जितानि पचन्त विद्योपचितान् शेषान् अन्तर्गतानात्मविदः कषायान् अवैमि रङ्गाधिपतेः सकाशात् अवेक्षमहनेषु जनेषु रक्षा उदारनादां मणिपादुके त्वाम् ओमित्यनुज्ञाक्षरमुद्गिरन्तीम् मधुद्विषस्वैरविकारहेतुः मञ्जुस्मनान् शिक्षयसीव मातः पर्यन्तभाजोर्मणिपादरक्षे पद्माधरण्योर्मणिनूपुराणि प्रास्थानिकेषु समयेषु समागतेषु प्राप्ता पदं परिचितं द्विजपुङ्गवेन पुष्णासि रङ्गर्पतेर्मणिपादुके त्वं पुण्याः घोषमिव गर्भमनिप्रणादैः आर्तध्वनेरुचितमुत्तरमन्तकाले कर्णेषु मञ्जुनिनदेन करिष्यसीति
वासं भजन्ति कृतिनो मणिपादरक्षे पुण्येषु देवि पुलिनेषु मरुद्भृधायाः दूत्ये बलेर्विमथने शकटस्य भङ्गे यात्रोत्सवेषु च विभोः प्रतिपन्नसख्या वीराजितानि बिरुदोपहितानि नूनम् मञ्जुस्वनैः प्रथयसे मणिपादुके त्वम् स्तोतुम् प्रवृत्तमपि माम् निगमस्तु ताम् त्वाम् व्यासज्यमानकरणम् विषयेष्वजस्रम् अन्तर्मणिध्वनिभिरच्युतपादुके त्वम् सम्बोधयस्वनुकलम् सहजानुकम्पा देवस्य दानवरिपोर्मणिपादरक्षे प्रस्थानमङ्गलविधौ प्रतिपन्ननादा मा भैष्टसाधवजिति स्वयमालपङ्क्तिम् जाने जगत्रितयरक्षणदीक्षिताम् त्वाम् स्वच्छन्दविभ्रमगतौ मणिपादुके त्वम् पादारविन्दमधिगम्य परस्य पुंसः जातस्वना प्रतिपदम् जपसीव सूक्तम् निद्रावणम् किमपि वैरिवरूथिनीनाम् रक्षार्थमाश्रितजनस्य समुज्जिघाने रङ्गेश्वरेशरदिशेषभुजङ्गतल्पात् नादास्तव श्रुतिसुखामणिपादरक्षे प्रस्थानशङ्खनिनदात् प्रथमे भवन्ति नित्यम् पदाम्बुरुहयोरिह गोपिकाम् त्वाम् गोपीजनप्रियतमो मणिपादरक्षे सम्पन्नघोषविभवाम् गतिभिर्निजाभिः प्रीत्येव न त्यजति रङ्गसमाश्रितोऽपि प्रायः पदावनि विभोः प्रणतार्तिहन्तुः प्रस्थानमङ्गलविधौ प्रथमोद्यतानि त्वच्छिञ्जिदानि सपदि स्वयमारभन्ते कालोचितान् कनककाहळशङ्खनादान् आम्रेडितश्रुतिगणैर्निनदैर्मनीनाम् आम्नाय वेद्यमनुभावमभङ्कुरम् ते उद्घास्यताम् नियतमिच्छसि सामगानाम् तानप्रदानमिव शौरिपदावनि त्वम् रथ्यासुरङ्गनृपतेर्मणिपादरक्षे त्वद्गर्भरत्नजनितो मधुरः प्रणादः सन्दर्शनोत्सुकधियाम् पुरसुन्दरीणाम् सम्पद्यते श्रवणमोहनमन्त्रघोषः आकस्मिकेषु समयेष्वपवार्यभृत्यान् अन्तःपुरम् विशति रङ्गपतौ सलीलम् व्यामोहनेन भवति सुदृशामधीते मञ्जुस्वनेन मदनोपनिषद्रहस्यम् यात्राविहारसमयेषु समुत्थितम् ते रङ्गाधिपस्य चरणावनिमञ्जुनादम् पर्याकुलेन्द्रियमृगग्रहणाय पुंसाम् सम्मोहनम् शबरगीतमिव प्रतीमः प्रायेण सह्यदुहितर्नदराजकन्या जामातुरागमनसूचनमीहमाना मञ्जुप्रणादसुभगैर्मणिपादुके त्वाम् अन्तर्युतामकृतयौतकरत्नखण्डैः नित्यम् विगारसमये निगमानुजातैः विक्षेपताण्डवितगर्भमणिप्रसूतैः नादैः स्वयम् नरकमर्दनपादरक्षे नादावसाननिलयम् वदसीव नाथम् साधारणेषु युवयोर्मणिपादरक्षे देवस्य दानवरिपोस्त्रिषु विक्रमेषु अद्यापि सिञ्जितमिषादनुवर्तमानम् न्यूनाधिकत्वविषयम् कलहम् प्रतीमः प्रायः पदावनि विभोः प्रणयापराधे मानग्रहम् शमयितुम् महिषी जनानाम् उच्चारयन्ति निनदैस्तव गर्भरत्नानि उद्घातमक्षरमुपाश्रय भारतीनाम्
अन्तश्चरेषु पवनेषु चितेष्वभिज्ञाः प्रत्यङ्मुखीं परिणमय्य मनः प्रवृत्तिम् आस्वादयन्ति सरसं मणिपादरक्षे नादावसानसमये भवति निनादम् दाक्षिण्यमत्र नियतं नियता सुधास्मिन् इत्युद्गतो नियतमच्युतपादरक्षे प्रत्येकसंशितपदस्तुतये भवत्योः सङ्घर्षवादरिव मध्यमणिप्रनादः सञ्जारकेळिकलहाजितगर्भरत्ना सांसिद्धिकं सकलजन्तुषु सार्वभौमम् रक्षार्थिनां प्रथयसीव पदावनित्वम् रङ्गेश्वरस्य निरवग्रहमानृशंस्यम् प्राप्तुं परं पुरुषयं पुरुषं मुनीनाम् अभ्यस्यतामनुदिनं प्रणवं त्रिमात्रम् श्रीरङ्गराजचरणामणिसिञ्जितं ते शङ्के समुन्नयन सामविशेषघोषम् नित्यं समाहितधिजामुपदर्शयन्ति नागेशयं किमपि धाम निजोर्ध्वभागे हृत्कर्णिकामनुगता मणिपादुके त्वं मञ्जुस्वना स्फुरसि वाग्भ्रमरी परेव मानेषु दानवरिपोर्मणिपादरक्षे त्वामाश्रितेषु निगमेष्ववधीरितेषु मञ्जुस्वनैर्वदसि मैवमितीव मातः वेळां निलङ्घयिषतो मनुजान् निरोद्धुम् क्रन्दत्सु कातरतया करणौ व्यपाये रङ्गोपशल्यशयितेषु जनेष्वलक्ष्यम् आसीदसि त्वरितमस्खलितानुकम्पा मातेव मञ्जुनिनदामणिपादुके त्वम् भास्वत्सुवर्णवपुषां मणिपादरक्षे पद्मासहाय पदपद्मविभूषणानाम् मञ्जीरसिञ्जितविकल्पितमञ्जुनादा मञ्जूषिकेव भवती निगमान्तवाचा रङ्गेशपादकमलात्वदधीनवृत्तेः अन्येषु केषुचिदलक्ष्यमनन्यवेद्यम् आम्नायगूढमबहिर्मणिभिः पणग्भिः नेदीयसां प्रथयसीव निजानुभावम् कालोपपन्नकरणात्यज निर्विचेष्टे जातश्रमे मयि जनार्दनपादरक्षे आश्वासनाय पुरतः प्रसरन्तु मातः वार्ताहरास्तव रवाः शमितार्तयो मे संरक्षणाय समये जगतां त्रयाणां यात्रासुरङ्गनृपतेरुपतस्थुषीषु सम्पत्स्यते श्रुतिसुखैर्मणिपादरक्षे मङ्गल्यसूक्तिरनघातव मञ्जुनादैः गर्भोपलैर्गमनवेगवशाद्विलोलैः वाचालिता मधुभिदो मणिपादुके त्वम् प्रस्तौषि भावितधियां पथि देवयाने प्रस्थानमङ्गलमृदङ्गविशेषघोषम् पर्यङ्कमाश्रितवतो मणिपादुके त्वम् पादं विगाय परिकल्पितमौनमुद्रा श्रोतुं प्रभोरवसरं दिशसीव मातः नाभीसरोजयितुमार्भकसामगीतम् भोगाय देवि भवते मणिपादरक्षे पद्मासहाजमधिरोप्यभुजङ्गतल्पे विश्वस्य गुप्तिमधिकृत्य विहारहीना वाचं यमा किमपि चिन्तयतीव कार्यम् नित्यप्रबोधसुभगे पुरुषे परस्मिन् निद्रामुपेयुषि तदेकविहारशीला मञ्जुस्वनं विजहति मणिपादुके त्वं संवेशमिच्छसि परं चरणान्तिकस्था लास्यं विहाय किमपि स्थितमाश्रयन्ति रङ्गेश्वरेण सहिता मणिमण्डपेषु
मञ्जुस्वनेषु वितरेष्वपि विश्वमेतत् मौनेन हन्त भवती मुखरीकरोति विस्मापितेव भवती मणिपादरक्षे वैरोचनेर्वितरणेन तथा विधेन एतावतालमिति देवि गृहीतपादा नाथं त्रिविक्रममवारयते वनादैः सामानिरङ्गर्पतिः सरसं च गीतं लीलागतेषु विनिवारयति स्वतन्त्रः श्रोतुं तव श्रुतिसुखानि विशेषवेदी मञ्जूनि काञ्चनपदावणि सिञ्चितानि तत्तादृशीं प्रथयता रुचिरां स्वरेखां वर्णाधिकेन मधुसूदनपादरक्षे पश्यन्ति चित्तनिकषे विनिवेश्य सन्तः मञ्जुस्वनेन तव नैगमिकं सुवर्णम् मुग्धस्य हन्त भवतीं स्तुवतो ममैतानि आकर्ण्य नूनमयथा यथ जल्पितानि इत्थं वदत्वमिति शिक्षयितुं प्रणादान् मञ्जूनुदीरयसि माधव पादुके त्वम् आदौ सहस्रमिति यत्सहसा मयोक्तम् तुष्टूषता निरवधिं महिमार्णवं ते आम्रेडयस्यथ किमेददमृश्यमाना मञ्जुस्वनेन मधुजिन्मणिपादुके त्वम् परिमितपरिबर्हं पादुके सञ्चरिष्णौ त्वयि विनिहितपादे लीलया रङ्गनाथे निजमजति विपञ्चीं नित्यमेकान्तसेवी निशमजितुमुदारान् नारदस्ते निनादान् विहरति विशिखायां रङ्गनाथे सलीलम् गमनवशविलोलैर्गर्भरत्नैः क्वणन्त्याः मणिवलयनिनादैर्मञ्जुळैस्ते दिशन्ति प्रतिवचनमुदारं पादुके पौरणार्यः अनुकृतसवनीयस्तोत्रशस्त्रां निनादैः अनुगतनिगमां त्वाम् आस्थितो रङ्गनाथः अनितरविबुधार्हं हव्यमास्वादयिष्यन् विशति चरणरक्षे यज्ञवाटं द्विजानाम् चरणकमलमेतद्रङ्गनाथस्य नित्यं शरणमिति जनानां दर्शयन्ति यथावत् प्रतिपदमपि हृद्यं पादुके स्वादुभावात् अनुवदति परं ते नादमाम्नाय पङ्क्तिः रहितभुजगतल्पे त्वत्सनाथे प्रजानां प्रतिभज शमनाय प्रस्थिते रङ्गनाथे प्रथममुदयमानः पादुके तूर्यघोषात् प्रतिफलति निनादः पाञ्चजन्ये त्वदीयः वकुलधरतनुस्त्वां संहितां यामपश्यः श्रुतिपरिषदि तस्याः सौरभं योजयन्ति हरिचरणसरोजामोदसम्मोदितायाः प्रतिपदरमणीयाः पादुके ते निनादाः तनुतनयनिघन्तुर्जैत्रयात्रानुकूले शरदुपगमकाले सह्यजामापतन्ति श्रुतिमधुरमुदारं शिक्षितं ते निनादं परिहृतनिजवासाः पादुके राजहंसाः विहरणसमयेषु प्रत्यहं रङ्गभर्तुः चरणनखमयूखैः सोत्तरीया विशुद्धैः परिणमयसि नादं पादुके गर्भरत्नैः दमयितुमिव शिष्यान् दीर्घिकाराजहंसान् परिषदि विरतायां पादुके रङ्गभर्तुः परिजनमपवार्य प्रस्थितस्यावरोधान् मणिनिकरसमुद्यन्मञ्जुनादापदेशात् अभिलपसि यथार्हं नूनमालोकशब्दम् गुरुजननियतं तद्गोपिकानां सहस्रं दिनकरतनयायाः सैकते दिव्यगोपः
वशमनयदयत्नाद्वंशनादानुजातैः तव खलु पदरक्षे तादृशैर्मञ्जुनादैः निजपदविनिवेशान् निर्विशेषप्रचारान् परिणमयसि भक्तान् रङ्गनाथो यथा माम् इति विहरणकाले मञ्जुसिञ्जाविशेषैः हितमुपदिशसीव प्राणिनां पादुके त्वम् अयमयमिति तैस्तैः कल्पितानध्वभेदान् प्रतिपदमवलोक्य प्राणिनां व्याकुलानाम् चटुलमणिकलापैः शौरिपादावनित्वम् मुकरयसि विहारैर्मुक्तिघण्टापथाग्र्यम् पदकमलमुदारं दर्शयन्ती मुरारेः कलमधुरनिनादा गर्भरत्नैर्विलोलैः विषमविषयतृष्णाव्याकुलानि प्रजानाम् अभिमुखयसि नूनं पादुके मानसानि मधुरिपुपदरक्षे मन्दबुद्धौ मयि त्वाम् अनवधिमहिमानं त्वत्प्रसादात् स्तुवाने मणिनिकरसमुत्थैर्मञ्जुनादैः कवीनाम् उपरमयसि तांस्तान् नूनमुत्सेकवादान् शरणमुपगते त्वां शार्ङ्गिणः पादरक्षे सकृदिति विधिसिद्धं त्यक्तु कामे विमोहात् प्रचलितमनिजालौ यञ्जितैः सिञ्जितैः स्वैः अलमलमिति नूनं वारयस्यादरेण विकलकरणवृत्तौ विह्वलाङ्गे विलक्षम् विलपति मयि मोहात् बिभ्रति शौरिपादम् परिसरमधिगन्तुं पश्य पादावनित्वम् प्रतिभजमखिलं मे भर्त्सयन्ती निनादैः करणविगमकाले कालहुङ्कारशङ्की द्रुतपदमुपगच्छन् दत्तहस्तः प्रियाभ्याम् परिणमयतु कर्णे रङ्गनाथ स्वयं नः प्रणवमिव भवत्याः पादुके मञ्जुनादम् कमलवनसखीं तां कौमुदीमुद्वहन्तम् सविधमुपनयन्ती तादृशं रङ्गचन्द्रम् प्रलयदिनसमुत्थान् पादुके मामकीनान् प्रशमय परितापान् शीतलैः सिञ्चितैः स्वैः प्रशमयतु भयं नः पश्चिमश्वासकाले रगसि विहरणं ते रङ्गनाथेन सार्धम् नियतमुनुविधत्ते पादुके यन्निनादः निखिलभुवनरक्षा घोषणा घोषलीलम् त्रिकविनिहितहस्तं चिन्तयित्वा कृतान्तम् गतपति हृदि मोहं गच्छता जीवितेन परिकलयतु बोधं पादुके सिञ्जितं ते त्वरयुतुमिव सज्जं त्वद्विधेयं मुकुन्दम् उपघ्नं संवित्तेरुपनिषदुपोद्धातवचनं तव श्रावं श्रावं श्रुतिसुभगमन्तर्मणिरवम् विजृम्भन्ते नूनं मधुमथनपादावनि मम द्रवीभूतद्राक्षा मधुरिमधुरीणाः फणितयः विलासैः क्रीणन्तो निखिलजनजेतांसि विविधाः विहारास्ते रङ्गक्षितिरमनपादावनिमुहुः विगाहन्तामन्तर्मम विलुटदन्तर्मणिशिला खलात्कारौ याजक्षरदमृतधारादमनयः श्रुतिश्रेणीस्थेयश्रुतिसुभगसिञ्जामुखरिताम् भजेमत्वां पद्मारमणचरणत्रायिनि परम् न मुद्रानिद्राणद्रविनकणदविश्राणनदशा विशालाहङ्कारं कमपि घनहुङ्कारपरुषम् तवैतच्छ्रीरङ्गक्षितिपतिपदत्रायिनि नृणाम् भवत्यागश्चिन्तारणरणकभङ्गाय रणितम् शरीरे स्वं भावं प्रथयति यदा कर्णनवशात् ननः कर्णे भावीयममघिषि घण्टा घनघनः परित्रस्ताः पुण्यद्रवपदनवेगात् प्रथमतः
क्षरद्भिः श्रीरङ्गक्षितिरमणपादावनि तदा पितामासुर्देवा बलिमथन सम्रम्भमनगैः प्रणादैस्ते सद्यः पदकमलविक्रान्तिपिशुनैः स्वेषु स्वेषु पदेषु किं नियमयस्यष्टौ दिशामीश्वरान् स्वैरालापकथा प्रवर्तयसि किं त्रय्या सहासीनया रङ्गेशस्य तमस्तलोकमहितं प्राप्ता पदाम्बोरुहम् मा भैषीरिति मामुदीरयसि वा मञ्जुस्वनैः पादुके रङ्गे देवि रथाङ्गपाणिचरणस्वच्छन्दलीला सखी स्तोकस्पन्दितरम्यविभ्रमगतिप्रस्तावकं तावकम् कालोपागतकालकिङ्करचमूहुङ्कारपारम्परी दुर्वारप्रतिभावदूकमनघं श्रोष्यामि सिञ्चारवम् त्वच्छिञ्चारवशर्कररससदास्वादात् सदा मुन्मदा मातर्माधवपादुके बहुविधां प्रायश्रुतिर्मुह्यति सारासारसकृद्विमर्शनपरिम्लानाक्षरग्रन्थिभिः ग्रन्थैस्त्वामिह वर्णयाम्यहमतस्त्रासत्रपावर्जितः तवाम्बकिलखेलतां गतिवशेन गर्भाश्मनां रमारमणपादुके किमपि मञ्जुभिः सिञ्चितैः पदस्तुतिविधायिभिस्त्वदनुभावसिद्धान्तिभिः सयोत्यकलहायितं श्रुतिशतं समापद्यते क्षिपति मणिपादरक्षे नादैर्नूनं समाश्रितत्राणे रङ्गेश्वरस्य भवति रक्षापेक्षा प्रतीक्षणविलम्बम् इति श्रीपादुकासहस्रे नादपद्धति